శ్రీ జగన్నాథస్య జ్వరపంచకం. శ్రాణदैक्यान् मनुसुततनौ जायते हि ज्वरादेर्दारोर्देहे प्रभवति कथं सोऽपि चित्रेषु चित्रं। वार्ता सत्यं त्रिभुवनपतिः श्रीजगन्नाथदेवः। श्राणादुरुग्णो विषमविषयस्तल्पशायी गृहान्तः। रोगाक्रान्तात् विकलहृदयो रत्नवेदीं न याति। पीडाग्रस्तो भजति न गदं दर्शनं नो ददाति। वैद्यादेशाज्वरसुशमनम् औषधीयं प्रलेपं देहे दत्त्वा विरसवदनाः सेवकास्तं यतन्ते। हाहाकारः सकलजगति व्याधिनाशः कदा स्यात्। भक्ता दुःखात् सजलनयना द्वारदेशं नमन्ति। भावग्राही मनुजमनसो भावनां सोऽप्यजानात्। दूतैर्भक्तान् वदति परमो यातचालारनाथं। रोगे नष्टे कतिपयदिने दिव्यनेत्रोत्सवो मे। यूयं सर्वे प्रमुदितमुखाः दर्शनं प्राप्स्यतैव। तस्मिन् काले मम च नगरे स्यन्दनीयां सुयात्रां। दृष्ट्वा ह्यष्टाः सुफलनिकरं नेष्यत स्वेच्छया वै। तापायादिकवारिणा सुरभिना स्रात्वा मुदा श्रीहरिर्हैमाद्रोगगतो महौषधिचयं तच्छान्तये सेवते। हे भक्ता यदि दारुदेह उदकात् प्राप्नोति कष्टं महत्। तापात्तापितमानवा बहुजलस्नानेन रुग्णा न किम्। इति श्री व्रजकिशोर त्रिपाठी विरचितं श्रीजगन्नाथस्य ज्वरपञ्चकं सम्पूर्णम्।